जने मम लोके वा सभायां राजद्वारे व्यवहारे व्यापारे वादे विवादे च सर्वदा यशो विजयं दापय दापय ह्रीं ॐ स्वाहा। आं ह्रीं क्रों ह्रीं श्रीं सौः दुर्विजय दुर्गे प्रपञ्चाक्रमित भोरभोन्तराल व्याप्त शरीरिणे मम शत्रुकार्य विध्वंसने मम कार्य सिद्धिकरी सकल रिपुमदभञ्जने मम लोके वा सभायां राजद्वारे व्यवहारे व्यापारे वादे विवादे च सर्वदा यशो विजयं दापय दापय ह्रीं ॐ स्वाहा। आं ह्रीं क्रों ह्रीं श्रीं सौहृदं विजय दुर्गे सर्वत्र यशो विजयं देहि देहि स्वाहा। आं ह्रीं क्रों ह्रीं श्रीं सौहृदं विजय दुर्गे प्रपञ्चाक्रमित भुवनभोन्तराल व्याप्त शरीरिणे मम शत्रुकार्य विध्वंसने मम कार्य सिद्धिकरी सकल रिपु मदभञ्जने मम लोके वा सभायां राजद्वारे व्यवहारे व्यापारे वादे विवादे च सर्वदा यशो विजयं दापय दापय ह्रीं ॐ स्वाहा। आं ह्रीं क्रों ह्रीं श्रीं सौहृदं विजय दुर्गे प्रपञ्चाक्रमित भुवनभोन्तराल व्याप्त शरीरिणे मम शत्रुकार्य विध्वंसने मम कार्य सिद्धिकरी सकल रिपु मदभञ्जने मम लोके वा सभायां राजद्वारे व्यवहारे व्यापारे वादे विवादे च सर्वदा यशो विजयं दापय दापय ह्रीं ॐ स्वाहा। आं ह्रीं क्रों ह्रीं श्रीं सौः दुं विजय दुर्गे प्रपञ्चाक्रमित भुवनभोन्तराल व्याप्त शरीरिणे मम शत्रुकार्य विध्वंसने मम कार्य सिद्धिकरी सकल रिपु मदभञ्जने मम लोके वा सभायां राजद्वारे व्यवहारे व्यापारे वादे विवादे च सर्वदा यशो विजयं दापय दापय ह्रीं ॐ स्वाहा। आं ह्रीं क्रों ह्रीं श्रीं सौहृदं विजय दुर्गे प्रपञ्चाक्रमित भुवनभोन्तराल व्याप्त शरीरिणे मम शत्रुकार्य विध्वंसने मम कार्य सिद्धिकरी सकल रिपु मदभञ्जने मम लोके वा सभायां राजद्वारे व्यवहारे व्यापारे वादे।